कनकधारा स्तोत्रम् अंगं हरेः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अंगीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधते वदने मुरारेः प्रेमत्रिप्रा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया श्यामे श्रियं दिशतु सागरशम्भवायाः विश्वामरेन्द्रपदवै भ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईसन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करिस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः वह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालामुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तदिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदियमन्थरमेक्षणार्धम् मन्दालसं चमकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किंचन विहंग शिशौ विषर्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहिष्ट कमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्टमो पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीते शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धो दधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानभिभवानि शरोरुहाक्षि त्वन्द्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमान शैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं दिग्गस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः श्री भगवत्पाद शंकर विरचितं कनकधारा स्तोत्रं संपूर्णं। हरि ओं तत्सत्। हरि ओं तत्सत्। हरि ओं तत्सत्।